ॐ आदिशङ्करस्तत्त्वोपदेशः गणपतिध्यानम्। शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। श्रीमहागणाधिपतये नमः। गुरुध्यानम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शिवादिगुरुभ्यो नमः। अथ आदिशङ्करस्तत्त्वोपदेशः। ॐ तत्त्वं पदार्थशुद्ध्यर्थं गुरुः शिष्यं वचोब्रवीत्। वाक्ये तत्त्वमसीत्यत्र त्वं पदार्थं विवेचय। न त्वं देहोऽसि दृश्यत्वाद् उपजात्यादिमत्वतः भौतिकत्वाद् अशुद्धत्वाद् अनित्यत्वात् तथैव च। अदृश्यो रूपहीनस्त्वं जातिहीनोऽप्यभौतिकः शुद्धनित्योऽसि दृग्रूपो घटो यद्वन्न दृग्भवेत्। न भवान् इन्द्रियाण्येषां करणत्वेन या श्रुतिः प्रेरकस्त्वं पृथक् तेभ्यो न कर्ता करणं भवेत्। नानैतान्येकरूपस्त्वं भिन्नस्तेभ्यः कुतः शृणु। न चैकेन्द्रियरूपस्त्वं सर्वत्राहं प्रतीतितः। न तेषां समुदायोऽसि तेषामन्यतमस्य च विनाशेऽप्यात्मधीः तावदस्ति स्यान्नैव मन्यथा। प्रत्येकम् अपि तान्यात्मा नैव तत्र नयं शृणु। नानास्वामिकदेहोऽयं नश्येद्भिन्नमताश्रयः नानात्माभिमतं नैव विरुद्धविषयत्वतः। स्वाम्यैक्ये तु व्यवस्था स्याद् एकपार्थिवदेशवत्। न मनस्त्वं न वा प्राणो जडत्वादेव चैतयोः गतमन्यत्र मे चित्तम् इत्यन्यत्वानुभूतितः। क्षुत्रुभ्यां पीडतः प्राणो ममायं चेति भेदतः तयोर्दृष्टा पृथक्ताभ्यां घटद्रष्टा घटाद्यथा। सुप्तो लीनास्ति या बोधे सर्वं व्याप्नोति देहकम् चिच्छायया च सम्बन्धा न सा बुद्धिर्भवान् द्विजा। नानारूपवती बोधे सुप्तो लीनाति चञ्चला यतो दृगेकरूपस्त्वं पृथक् तस्य प्रकाशकः। सुप्तौ देहाद्यभावेऽपि साक्षी तेषां भवान्यतः सानुभूतिस्वरूपत्वान् नान्यस्तस्यास्ति भासकः। प्रमाणं बोधयन्तं तं बोधं मानेन ये जनाः बभुत्स्यन्ते त एधोभिः दग्धुं वाञ्छन्ति पावकम्। विश्वमात्मानुभवति तेनासौ नानुभूयते विश्वं प्रकाशयत्यात्मा तेनासौ न प्रकाश्यते। ईदृशं तादृशं नैतन्न परोक्षं सदेव यत् तद्ब्रह्म त्वं न देहादिदृश्यरूपोऽसि सर्वदृक्। इदं त्वेनैव यद्भाति सर्वं तच्च निषिध्यते। अवाच्य तत्त्वमनिदं न वेद्यं स्वप्रकाशतः। सत्यं ज्ञानमनन्तं च ब्रह्मलक्षणमुच्यते। सत्यत्वाज्ञानरूपत्वाद् अनन्तत्वात् त्वमेव हि
सति देहाद्युपाधौ स्याद् जीवस्तस्य नियामकः ईश्वरः शक्त्युपाधित्वाद् द्वयोर्बाधे स्वयं प्रभः अपेक्षतेऽखिलैर्मानैः न यन्मानमपेक्षते वेदवाक्यं प्रमाणं तद्ब्रह्मात्मावगतौ मतम् अतो हि तत्त्वमस्यादि वेदवाक्यं प्रमाणतः ब्रह्मणोऽस्ति यया युक्त्या स्वास्माभिः सम्प्रकीर्त्यते शोधिते त्वं पदार्थे हि तत्त्वम् अस्यादिचिन्तितम् सम्भवेन्नान्यथा तस्मात् शोधनं कृतमादितः देहेन्द्रियादिधर्माण्यः स्वात्मन्यारोपयन्मृषा कर्तृत्वाद्यभिमानी च वाच्यार्थत्वं पदस्य सः देहेन्द्रियादिसाक्षी यस्तेभ्यो भाति विलक्षणः स्वयं बोधस्वरूपत्वाद् लक्ष्यार्थस्त्वं पदस्य सः वेदान्तवाक्यसंवेद्य विश्वातीताक्षराद्वयम् विशुद्धं यत्स्वसंवेद्यं लक्ष्यार्थः तत्पदस्य सः सामानाधिकरण्यं हि पदयोस्तत्त्वमूर्ध्वयोः सम्बन्धस्थेन वेदान्तैः ब्रह्मैक्यं प्रतिपाद्यते भिन्नप्रवृत्तिहेतुत्वे पदयोरेकवस्तुनि वृत्तित्वं यत्तथैवाक्यं विभक्त्यन्तकयोस्तयोः सामानाधिकरण्यं तत् सम्प्रदायिभिरीरितं तथा पदार्थयोरेव विशेषणविशेष्यताम् अयं सः सोऽयमितिवत् सम्बन्धो भवति द्वयोः प्रत्यक्त्वं सद्वितीयत्वं परोक्षत्वं च पूर्णता परस्परविरुद्धं स्यात् ततो भवति लक्षणा लक्ष्यलक्षणसम्बन्धः पदार्थप्रत्यगात्मनोः मानान्तरोपरोधश्च मुख्यार्थस्यापरिग्रहे मुख्यार्थस्या विना भूते प्रवृत्तिः लक्षणोच्यते त्रिविधा लक्षणाज्ञेया जहत्यजहति तथा अन्यो भयात्मिका ज्ञेया तत्राध्या नैव सम्भवेत् वाच्यार्थम् अखिलं त्यक्त्वा वृत्तिः स्याद्ध्या तदन्विते गङ्गायां घोषयितिवद् जहति लक्षणा हि सा वाच्यार्थस्यैकदेशस्य प्रकृते त्याग इच्यते जहति सम्भवेन्नैव सम्प्रदायविरोधतः वाच्यार्थमपरित्यज्य वृत्तिरन्यार्थकेतुया कथितेयमजहति शोणोऽयं धावतीतिवत् न सम्भवति साप्यत्र वाच्यार्थेति विरोधतः विरोधांशपरित्यागो दृश्यते प्रकृते यतः वाच्यार्थस्यैकदेशं च परित्यज्यैकदेशकम् या बोधयति सा ज्ञेया तृतीया भागलक्षणा सोऽयं विप्र इदं वाक्यं बोधयत्यादितस्तथा तत्कालत्वविशिष्टं च तथैतत्कालसंयुतम् अतस्तयोर्विरुद्धं तत्तत् कालत्वादिधर्मकम् त्यक्त्वा वाक्यं यथा विप्र पिण्डं बोधयतीरितम् तथैव प्रकृते तत्त्वम् असीत्यत्र श्रुतौ शृणु प्रत्यक्त्वादीन् परित्यज्य जीवधर्मांस्त्वमपदात् सर्वज्ञत्वपरोक्षादीन् परित्यज्य ततः पदात् शुद्धं कूटस्थमद्वैतं बोधयत्यादरात् परम् तत्त्वमोहो
पदयोरैक्यम् एव तत्त्वमसीत्यलम्। इत्थम् ऐक्यवबोधेन सम्यग् ज्ञानम् दृढम् नयैः। अहम् ब्रह्मेति विज्ञानम् यस्य शोकम् तरस्त्यसौ। आत्मा प्रकाशमानोऽपि महावाक्यैः तथैकता। तत्त्वमोर्बोध्यतेऽथापि पौर्वापर्यानुसारतः। तथापि शक्यते नैव श्रीगुरोः करुणाम् विना अपरोक्षयितुम् लोके मूढैः पण्डितमानिभिः। अन्तःकरणसंशुद्धौ स्वयं ज्ञानम् प्रकाशते। वेदवाक्यैरतः किं स्याद् गुरुणेति न साम्प्रतम्। आचार्यवान् पुरुषो हि वेदेत्येवं श्रुतिर्जगौ। अनादाविह संसारे बोधको गुरुरेव हि। अतो ब्रह्मात्मवस्त्वैक्यम् ज्ञात्वा दृश्यमसत्तया। अद्वैते ब्रह्मणि स्थेयम् प्रत्यग्ब्रह्मात्मना सदा। तत् प्रत्यक्षात् परिज्ञातम् अद्वैतब्रह्मचिद्घनम्। प्रतिपाद्यम् तदेवात्र वेदान्तैः न द्वयम् जडम्। सुखरूपम् चिदद्वैतम् दुःखरूपम् असज्जडम्। वेदान्तैः तद्वयम् सम्यक् निर्णीतम् वस्तुतो नयात्। अद्वैतम् एव सत्यम् त्वम् विद्धि द्वैतमसत्तदा। शुद्धे कथमशुद्धः स्याद् दृश्यम् मायामयम् ततः। शुक्तौ रूप्यम् मृषा यद्वत् तथा विश्वम् परात्मनि। विद्यते न स्वतः सत्त्वम् नासतः सत्त्वमस्ति वा। बाध्यत्वान्नैव सद्वैतम् नासत्प्रत्यक्षभानतः। सदसन्न विरुद्धत्वाद् अतो निर्वाच्यमेव तत्। यः पूर्वमेक एवासीत् सृष्ट्वा पश्चादिदम् जगत्। प्रविष्टो जीवरूपेण स एवात्मा भवान् परः। सच्चिदानन्द एव त्वम् विस्मृत्यात्मतया परम्। जीवभावमनुप्राप्तः स एवात्मासि बोधतः। अद्वयानन्दचिन्मात्रः शुद्धः साम्राज्यमागतः। कर्तृत्वादीनि यान्यासम् त्वयि ब्रह्माद्वये परे। तानीदानीं विचार्य त्वम् किं स्वरूपाणि वस्तुतः। अत्रैव शृणु वृत्तान्तमपूर्वम् श्रुतिभाषितम्। कश्चिद् गान्धारदेशीयो महारत्नविभूषितः स्वगृहे स्वाङ्गणे सुप्तः प्रमत्तः सन् कदाचन। रात्रौ चौरः समागत्य भूषणानां प्रलोभितः। बद्धः देशान्तरं चौरैः नीतः सन् गहने वने। भूषणान्यप्रहृत्यापि बद्धाक्षकरपादकः। निक्षिप्तो विपिनेतीव कुशकण्टकवृश्चिकैः। व्यालव्याघ्रादिभिश्चैव सङ्कुले तरुसङ्कटे। व्यालादिदुष्टसत्त्वेभ्यो महारण्ये भयातुरः। शिलाकण्टकदर्भाद्यैः देहस्य प्रतिकूलकैः। क्रियमाणे विलुठने विशीर्णाङ्गो समर्थकः। क्षुत्रिडा तपवायज्ञादिभिः तप्तोतितापकैः। बन्धमुक्तौ तथा देशप्राप्तामेव सुदुःखदीः। ददृशे किञ्चिदाक्रोशान् नैकं तत्रैव तस्थिवान्। तथा रागादिभिर्वर्गैः शत्रुभिः दुःखदायिभिः। चौरैर्देहाभिमानाद्यैः स्वानन्दघनहारिभिः। ब्रह्मानन्दे प्रमत्तः स्वाज्ञाननिद्रावशीकृतः।
बद्धस्त्वं बन्धनैर्भोग तृष्णाज्वरादिभिर्दृढम् अद्वयानन्दरूपा त्वां प्रच्याव्यातीव धूर्तकैः दूरनीतोऽसि देहेषु संसारारण्यभूमिषु सर्वदुःखनिदानेषु शरीरादित्रयेषु च नानायोनिषु कर्मान्धवासनानिर्मितासु च प्रवेशितोऽसि सृष्टोऽसि बद्धः स्वानन्ददृष्टितः अनादिकालमारभ्य दुःखं चानुभवन् सदा जन्म मृत्यु जरादोष नरकादि परम्पराम् निरन्तरं विषण्णोऽनुभवम् अत्यन्तशोकवान् अविद्याभूतबन्धस्य निवृत्तौ दुःखदस्य च स्वरूपानन्दसम्प्राप्तौ सत्योपायं न लब्धवान् यथा गान्धारदेशीयात् चिरं दैवाद्दयालुभिः कैश्चित्पान्तैः परिप्राप्तैः मुक्तदृष्ट्यादिबन्धनः सः स्वस्थैरुपदिष्टश्च पण्डितो निश्चितात्मकः ग्रामाद् ग्रामान्तरं गच्छेन् मेधावी मार्गतत्परः गत्वा गान्धारदेशं स स्वगृहं प्राप्य पूर्ववत् बान्धवैः सम्परिष्वक्तः सुखी भूत्वा स्थितोऽभवत् त्वमप्येवमनेकेषु दुःखदायिषु जन्मसु भ्रान्तो दैवाच्छुभे मार्गे जातः श्रद्धः सुकर्मकृत् वर्णाश्रमाचारपरो वाप्त पुण्यमहोदयः ईश्वरानुग्रहाल्लब्धो ब्रह्मविद् गुरुसत्तमः विधिवत् कृतसन्न्यासो विवेकादियुतः सुधीः प्राप्तो ब्रह्मोपदेशोऽध्य वैराग्याभ्यासतः परम् पण्डितस्तत्र मेधावी युक्त्या वस्तुविचारयन् निदिध्यासनसम्पन्नः प्राप्तो हि त्वं परं पदम् अतो ब्रह्मात्मविज्ञानम् उपदिष्टं यथाविधि मयाचार्येण ते धीर सम्यक् तत्र प्रयत्नवान् भूत्वा विमुक्तबन्धस्त्वं छिन्नद्वैतात्मसंशयः निर्द्वन्द्वो निःस्पृहो भूत्वा विचरस्व यथा सुखम् वस्तुतो निष्प्रपञ्चोऽसि नित्यमुक्तः स्वभावतः न ते बन्धविमोक्षौ स्तः कल्पितौ तौ यतस्त्वयि न निरोधो न चोत्पत्तिः न बद्धो न च साधकः न मुमुक्षुः न वै मुक्त इत्येषा परमार्थता श्रुतिसिद्धान्तसारोऽयं तथैव त्वं स्वया धिया संविचार्य निदिध्यास्य निजानन्दात्मकं परम् साक्षात्कृत्वा परिच्छिन्ना द्वैतब्रह्माक्षरं स्वयं जीवन्नेव विनिर्मुक्तो विश्रान्तः शान्तिमाश्रय विचारणीया वेदान्तो वन्दनीयो गुरुः सदा गुरूणां वचनं पथ्यं दर्शनं सेवनं नृणाम् गुरुर्ब्रह्मा स्वयं साक्षात् सेव्यो वन्द्यो मुमुक्षुभिः नोद्वेजनीय एवायं कृतज्ञेन विवेकिनाम् यावदायुस्त्वया वन्ध्यो वेदान्ता गुरुरीश्वरः मनसा कर्मणा वाचा श्रुतिरेवैष निश्चयः भवाद्वैतं सदा कुर्यात् क्रियाद्वैतं न कर्हिचित् अद्वैतं त्रिषु लोकेषु नाद्वैतं गुरुणा सह ॐ इति श्रीमत् परमहंस परिव्राजकाचार्यस्य श्री गोविन्द भगवत् पूज्यपाद शिष्यस्य
श्रीमच्छङ्करभगवतः कृतौ तत्त्वोपदेशः सम्पूर्णा क्षमा प्रार्थना यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमा ॐ आदिशङ्करस्तत्त्वोपदेशः गणपतिध्यानम् शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये श्रीमहागणाधिपतये नमः गुरुध्यानम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः शिवादिगुरुभ्यो नमः अथ आदिशङ्करस्तत्त्वोपदेशः ॐ तत्त्वं पदार्थशुद्ध्यर्थं गुरुः शिष्यं वचोब्रवीत् वाक्ये तत्त्वमसीत्यत्र त्वं पदार्थं विवेचय न त्वं देहोऽसि दृश्यत्वाद् उपजात्यादिमत्वतः भौतिकत्वाद् अशुद्धत्वाद् अनित्यत्वात् तथैव च अदृश्यो रूपहीनस्त्वं जातिहीनोऽप्यभौतिकः शुद्धनित्योऽसि दृग्रूपो घटो यद्वन्न दृग्भवेत् न भवान् इन्द्रियाण्येषां करणत्वेन या श्रुतिः प्रेरकस्त्वं पृथक्तेभ्यो न कर्ता करणं भवेत् नानैतान्येकरूपस्त्वं भिन्नस्तेभ्यः कुतः शृणु न चैकेन्द्रियरूपस्त्वं सर्वत्राहं प्रतीतितः न तेषां समुदायोऽसि तेषामन्यतमस्य च विनाशेऽप्यात्मधीः तावदस्ति स्यान्नैव मन्यथा प्रत्येकम् अपि तान्यात्मा नैव तत्र नयं शृणु नानास्वामिकदेहोऽयं नश्येद्भिन्नमताश्रयः नानात्माभिमतं नैव विरुद्धविषयत्वतः स्वाम्यैक्ये तु व्यवस्था स्याद् एकपार्थिवदेशवत् न मनस्त्वं न वा प्राणो जडत्वादेव चैतयोः गतमन्यत्र मे चित्तम् इत्यन्यत्वानुभूतितः क्षुत्रुभ्यां पीडतः प्राणो ममायं चेति भेदतः तयोर्दृष्टा पृथक्ताभ्यां घटद्रष्टा घटाद्यथा सुप्तो लीनास्ति या बोधे सर्वं व्याप्नोति देहकम् चिच्छायया च सम्बन्धा न सा बुद्धिर्भवान् द्विजा नानारूपवती बोधे सुप्तो लीनाति चञ्चला यतो दृगेकरूपस्त्वं पृथक् तस्य प्रकाशकः सुप्तौ देहाद्यभावेऽपि साक्षी तेषां भवान्यतः सानुभूतिस्वरूपत्वान् नान्यस्तस्यास्ति भासकः प्रमाणं बोधयन्तं तं बोधं मानेन ये जनाः बभुत्स्यन्ते त एधोभिः दग्धुं वाञ्छन्ति पावकम् विश्वमात्मानुभवति तेनासौ नानुभूयते विश्वं प्रकाशयत्यात्मा
तेनासौ न प्रकाश्यते। ईदृशं तादृशं नैतन्न परोक्षं सदेव यत् तद्ब्रह्म त्वं न देहादिदृश्यरूपोऽसि सर्वदृक्। इदं त्वेनैव यद्भाति सर्वं तच्च निषिध्यते। अवाच्य तत्त्वमनिदं न वेद्यं स्वप्रकाशतः। सत्यं ज्ञानमनन्तं च ब्रह्मलक्षणमुच्यते। सत्यत्वात् ज्ञानरूपत्वाद् अनन्तत्वात् त्वमेव हि। सति देहाद्युपाधौ स्याद् जीवस्तस्य नियामकः। ईश्वरः शक्त्युपाधित्वाद् द्वयोर्बाधे स्वयं प्रभः। अपेक्षतेऽखिलैर्मानैः न यन्मानमपेक्षते। वेदवाक्यं प्रमाणं तद्ब्रह्मात्मावगतौ मतम्। अतो हि तत्त्वमस्यादि वेदवाक्यं प्रमाणतः। ब्रह्मणोऽस्ति यया युक्त्या स्वास्माभिः सम्प्रकीर्त्यते। शोधिते त्वं पदार्थे हि तत्त्वम् अस्यादिचिन्तितम्। सम्भवेन्नान्यथा तस्मात् शोधनं कृतमादितः। देहेन्द्रियादिधर्माण्यः स्वात्मन्यारोपयन्मृषा। कर्तृत्वाद्यभिमानी च वाच्यार्थत्वं पदस्य सः। देहेन्द्रियादिसाक्षी यस्तेभ्यो भाति विलक्षणः। स्वयं बोधस्वरूपत्वाद् लक्ष्यार्थस्त्वं पदस्य सः। वेदान्तवाक्यसंवेद्य विश्वातीताक्षराद्वयम्। विशुद्धं यत्स्वसंवेद्यं लक्ष्यार्थः तत्पदस्य सः। सामानाधिकरण्यं हि पदयोस्तत्त्वमूर्ध्वयोः। सम्बन्धस्थेन वेदान्तैः ब्रह्मैक्यं प्रतिपाद्यते। भिन्नप्रवृत्तिहेतुत्वे पदयोरेकवस्तुनि। वृत्तित्वं यत्तथैवाक्यं विभक्त्यन्तकयोस्तयोः। सामानाधिकरण्यं तत् सम्प्रदायिभिरीरितम्। तथा पदार्थयोरेव विशेषणविशेष्यताम्। अयं सः सोऽयमितिवत् सम्बन्धो भवति द्वयोः। प्रत्यक्त्वं सद्वितीयत्वं परोक्षत्वं च पूर्णता। परस्परविरुद्धं स्यात् ततो भवति लक्षणा। लक्ष्यलक्षणसम्बन्धः पदार्थप्रत्यगात्मनोः। मानान्तरोपरोधश्च मुख्यार्थस्यापरिग्रहे। मुख्यार्थस्याविनाभूते प्रवृत्तिः लक्षणोच्यते। त्रिविधा लक्षणाज्ञेया जहत्यजहति तथा। अन्यो भया